अद्य वर्तमानकाले नाट्यशास्त्रं कथं महनीयतां भजति, वैश्विकसन्दर्भे समग्रेऽपि संसारे नाट्यशास्त्रस्य इदानीम् अभ्यासः नितराम् उपादेयताम् आवहति इति मया पूर्वम् उक्तम्। इदानीं नाट्यशास्त्रं कीदृशं नाट्यशास्त्रं वर्तते इति विषयमधिकृत्य किञ्चित् सामान्यवार्तां करोमि, सामान्यां चर्चां करोमि। नाट्यशास्त्रं नाम ग्रन्थः वर्तते, नाट्यशास्त्रं नाम कापि महती परम्परापि वर्तते। ग्रन्थस्य नाम अपि नाट्यशास्त्रं, तत् 36 अध्यायात्मको ग्रन्थः नाट्यशास्त्रमित्यभिधीयते। भरतमुनिः तस्य प्रणेता। किन्तु समग्रेऽपि भारते या भारतीया नाट्यपरम्परा वर्तते तस्य पर्यायभूतं नाट्यशास्त्रं वर्तते। अतएव सा समग्रापि परम्परा नाट्यशास्त्रमित्यभिधीयते। केवलं पुस्तकमात्रं ग्रन्थमात्रं नाट्यशास्त्रं नैव वर्तते। समग्रायाः परम्परायाः पर्यायरूपं वस्तुतः नाट्यशास्त्रं वर्तते। नाट्यशास्त्रं नाम यः ग्रन्थः वर्तते तस्यापि अत्यन्तमेव माहात्म्यं वर्तते, यतोहि एतादृशः ग्रन्थः समग्रेऽपि संसारे अन्यो नास्ति। नाट्यस्य सर्वाङ्गीणं प्रतिपादनम् अत्र कृतं, किन्तु नाट्यानुषङ्गिन्यो याः कलाः सन्ति, सङ्गीतं वा, वास्तुकला वा, काव्यं वा, काव्यशास्त्रं वा, अभिनयस्य सर्वे अङ्गाः, वास्तुशास्त्रम् इत्यादीनि नानाशास्त्राणि अत्र विरचितानि। यतोहि न तज्ज्ञानं न तच्छिल्पं न सा विद्या न सा कला, नासौ योगो न तत्कर्म, नाट्येऽस्मिन् यन्न योज्यते इति भरतमुनिना ब्रह्मणो मुखात् प्रथमे अध्याये एव, नाट्येऽस्मिन् यन्न दृश्यते इति भरतमुनिना प्रथमे अध्याये एव ब्रह्मणो मुखात् उदीरितम्। अतएव समग्राणि शास्त्राणि, समग्राः विषयाः, नानाज्ञानपरम्पराः, कलाः अस्मिन् नाट्यकर्मणि विश्रान्ताः भवन्ति। नाट्यकर्मणि प्रावीण्याय एतासां सर्वासां विद्यानां, कलानां, शास्त्राणां ज्ञानं परमावश्यकं। वेदवेदाङ्गानां ज्ञानं परमावश्यकं। ज्ञानपरम्पराणां दर्शनानाम् अपि ज्ञानं परमावश्यकम्। अभिनयस्य प्रावीण्यम् अवश्यमेव स्यात्। वास्तुशास्त्रस्य, सङ्गीतशास्त्रस्य, अभिनयकलायाः अपि पारङ्गतत्वं तत्र स्यात् इति महान् भारः नाट्यशास्त्र अध्येतॄणां, नाट्यशास्त्राभ्यासकर्तॄणां स्कन्धेषु वरीवर्तीति न संशयितिः। किन्तु नाट्यशास्त्रं नाम यो ग्रन्थः वर्तते तस्याध्ययनेनापि समग्रा इयं या महती परम्परा वर्तते तस्याः प्रकाशः भवति। अतएव नाट्यशास्त्रम् अवश्यमेव अध्येतव्यम्। एतत् नाट्यशास्त्रं नाम ग्रन्थः कीदृशः वर्तते? महावाक्यात्मकोऽयं ग्रन्थः वर्तते। महावाक्यायमानं नाट्यशास्त्रं नाम पुस्तकं वर्तते इति अभिनवगुप्तपादाचार्याः तार्किकदृष्ट्या साधयन्ति। केचन पूर्वेपि आचार्याः एतत् आक्षेपं कुर्वन्ति स्म यत् नाट्यशास्त्रे कापि अन्वितिः नास्ति, विषयाणाम् अन्वितिः नास्ति। क्वचित् एकः विषयः गृहीतः, तं परित्यज्य अन्यः विषयः गृहीतः, तत्र क्रमो न वर्तते। एकेन केनापि ग्रन्थकर्त्रा प्रणीतम् एतत् शास्त्रं नास्ति इति अपरः आक्षेपः। अभिनवगुप्तेन एतादृशानाम् आक्षेपानां निराकरणं कृत्वा महावाक्यं वर्तते नाट्यशास्त्रम् इति स्थापितं। तो नाट्यशास्त्रं महावाक्यं कथं वर्तते? महावाक्यस्य किं लक्षणम्? अस्माकं साहित्यशास्त्रे, काव्यशास्त्रे महावाक्यस्य यद् लक्षणं तदेव अहम् उद्धरामि। वेदान्ते महावाक्यम् अन्यथा भवति, किन्तु वाक्यानां समूहो महावाक्यम्। आकांक्षा योग्यता सन्निधिमतां पदानां समुच्चयः वाक्यम्। तो पदानां समूहः वाक्यं। कीदृशानां पदानाम्? आकांक्षा योग्यता सन्निधि युक्तानां पदानां समुच्चयः समूहो वा वाक्यम्। और वाक्यानां समुच्चयः समूहो वा महावाक्यम्।
अतएव वाक्ये यथा आकांक्षा योग्यता सन्निधिर्भवति परस्परं पदेषु पदेषु परस्परम आकांक्षा स्यात् पदेषु या क्रिया प्रतिपादिता यत् कर्म प्रतिपादितं तत् प्रतिपादन क्षमता स्यात् कार्यकर्तृत्वं स्यात् अग्निना सिञ्चति इति तत्र अग्नौ सेचन योग्यता नास्ति अतएव योग्यताया अभावे वाक्यं न भवति। आकांक्षा योग्यता सन्निधि पदाः परस्परं सन्निधौ स्युः एकं पदम् उच्चारितम् अनन्तरं द्वितीयं पदम् एकहोरा पश्चात् उच्चारितम् अतएव वाक्यं तत्र न भवति। एतादृशं रामः इति पदम् उक्त्वा एकहोरानन्तरं गच्छति इति यदि उच्यते तर्हि रामो गच्छति इति वाक्यं न भवति। अतएव सन्निधि स्यात्। तो आकांक्षा योग्यता सन्निधिमतां पदानां समूहः वाक्यं वाक्योच्चयो महावाक्यम् इति महावाक्यस्य लक्षणं साहित्यदर्पणकारेण प्रदत्तं। रामायण महाभारतादीनि महाकाव्यानि महावाक्यस्य उदाहरणानि तेन प्रोक्तानि। यतो हि यथा वाक्ये आकांक्षा योग्यता सन्निधिर्भवति परस्परं तथैव वाक्यानां समूह रूपं यद् महावाक्यं भवति तत्रापि आकांक्षा योग्यता सन्निधिर्भवेत् इति महावाक्यस्य लक्षणं साहित्यशास्त्रसम्मतं भवति। नाट्यशास्त्रम् एतादृशं महावाक्यं वर्तते। महावाक्ये परस्परम् अन्वितिः स्यात् एकवाक्यता स्यात्। यथा पदाः मिलित्वा एकं वाक्यं निर्मान्ति पदानां समूहेन एकं वाक्यं निष्पद्यते तथैव वाक्यानां समूहेन महावाक्यं निष्पद्यते। यथा अन्वितिर्भवति एकस्मिन् वाक्ये रामेण रावणः हतः इति वाक्ये समग्रोऽपि अर्थः अन्वितः वर्तते सुसङ्गतः वर्तते तत्र सन्निधिर्वर्तते आकांक्षा वर्तते पदेषु सन्निधिर्वर्तते अतएव आकांक्षा योग्यता सन्निधिमतां पदानां समूहः वर्तते रामः रावणं हतवान् इति वाक्यं। किन्तु समग्रमपि रामायणं महावाक्यं वर्तते यतो हि एतादृशानां वाक्यानां परस्पर आकांक्षा योग्यता सन्निधिमतां वाक्यानां समूहः तत्र महावाक्यं जायते। यथा रामायणं महावाक्यं महाभारतं वा महावाक्यं रघुवंशं वा महावाक्यं तथैव नाट्यशास्त्रमपि महावाक्यं तत्र विषयाणाम् अन्वितिर्वर्तते। ये विषयाः तत्र प्रतिपादिताः तत्र योग्यता वर्तते। पदेषु वाक्येषु परस्परं वाक्येषु ये अध्यायाः सन्ति तेषु परस्परं आकांक्षा योग्यता सन्निधिर्वर्तते। समग्रेपि नाट्यशास्त्रे प्रति अध्यायं प्रति वाक्यं प्रति कारिका आकांक्षा योग्यता सन्निधिर्वर्तते। अतएव नाट्यशास्त्रमपि महावाक्यं। तत्र महावाक्यं कथं साधयितुं शक्नुमः। प्रथमे अध्याये उक्तं यत् केचन मुनयः आगत्य भरतमुनिं पपृच्छुः भरतमुनिं प्रति जिज्ञासां कृतवन्तः। ते ऊचुः यत् अद्य अनध्यायदिनं वर्तते अवकाशः वर्तते भवताम् आश्रमे। एतेन ज्ञायते यत् भरतमुनिः प्रतिदिनं नाट्यशास्त्रस्य नाट्यवेदस्य अध्यापनं करोति स्म। तस्मिन् दिने अमावास्या वा स्यात् प्रतिपदा वा स्यात् अनध्यायदिनं वर्तते। अतएव नाट्यवेदस्य अभ्यासः रिहर्सल् नाटकानां प्रयुज्यमानानाम् अभ्यासो वा नाट्यवेदस्य अध्यापनं वा तस्मिन् दिने न भवति स्म। अतएव केचन मुनयः ये जिज्ञासवः आसन् ते मुनयोऽपि केचन मीमांसकाः स्युः क्वचित् नैयायिकाः स्युः तेऽपि ज्ञानिनः सन्ति किन्तु नाट्यवेदं न जानन्ति। अतएव नाट्यवेद विषये जिज्ञासवः ते सन्ति। नाट्यवेद को समझने के लिए कुछ मुनि आत्रेय प्रमुख आत्रेय आदि भरत मुनि के पास आकर के 5 प्रश्न करते हैं। नाट्यवेदः कथं ब्रह्मन् उत्पन्नः कस्य वा कृते किं कत्यङ्गः किं प्रमाणश्च प्रयोगश्चास्य कीदृशः इति 5 प्रश्नाः तत्र भवन्ति। हे ब्रह्मन् नाट्यवेदः कथम् उत्पन्नः इति प्रथमः प्रश्नः। कस्य वा कृते उत्पन्नः इति द्वितीयः प्रश्नः। कत्यङ्गः कानि कानि अङ्गानि अस्य भवन्ति एतेषु अङ्गेषु परस्परं कीदृशः सम्बन्धः इति अङ्गविषये प्रश्नः। किं प्रमाणः एतस्य नाट्यवेदस्य प्रमाणं किं व प्रयोगश्चास्य कीदृशः अस्य प्रयोगः कथं भवति रङ्गमञ्चे वा प्रयोगः श्रोत्रीणां दर्शकानां प्रेक्षकाणां समक्षं प्रयोगः अस्य कीदृशः भवति इति 5 प्रश्नाः आत्रेयप्रमुखैः आत्रेयादिभिः मुनिभिः भरतमुने
समक्षम उपस्थापिता ते जिज्ञासवः आसन् तेऽपि ज्ञानिनः किन्तु नाट्यवेदं न जानन्ति। भरतमुनिना एतेषां पञ्चप्रश्नानां समाधानाय यद्यदुक्तं तेन नाट्यशास्त्रं निर्मितं। तस्य संग्रहं कृत्वा परस्तात् शिष्यैः नाट्यशास्त्रं नाम ग्रन्थः, नाट्यशास्त्रं नाम पुस्तकं संहितारूपेण सङ्कलितम्। अतएव नाट्यशास्त्रमपि संहिता वर्तते, महाभारतमपि संहिता वर्तते। ऋग्वेदः, सामवेदः, यजुर्वेदः, अथर्ववेदः एते सर्वे वेदाः संहिताः सन्ति। संहिता नाम किं? सङ्कलनं। मन्त्राः पूर्वं शताब्दीनां पूर्वं, सहस्राब्दी पूर्वं, दशसहस्रवर्षं पूर्वं साक्षात् कृताः। परस्तात् तेषां व्यासमुनिना अन्येन मुनिना वा सङ्कलनं कृत्वा चतस्रः संहिताः निर्मिताः। एवमेव भरतमुनिना यद्यदुक्तं नाट्यवेदस्य व्याख्याने तत्सर्वम् आत्रेयप्रमुखैः मुनिभिः श्रुतं। भरतस्य ये शिष्याः तत्र उपस्थिताः आसन् तैः तस्य संहिता निर्मिता। एवं च प्रोक्तग्रन्थोऽयं वर्तते। पाणिने अष्टाध्यायी ग्रन्थानां काश्चन कोटयः निर्धारिताः। श्रुतिः भवति, श्रुतग्रन्थो भवति, प्रोक्तग्रन्थो भवति। तो अन्येन केनापि आचार्येण जिज्ञासूनां प्रबोधाय उच्यते यत् किमपि ग्रन्थरूपेण स्वयं तेन नैव लिख्यते, कर्गदे तेन नैव लिख्यते लेखनीं गृहीत्वा, किन्तु उच्यते तस्य संकलनं यथा स्मृति यथा श्रुति शिष्यैः परस्तात् क्रियते। एतादृशः प्रोक्तः ग्रन्थः अयं वर्तते। तत्र सर्वत्र अन्वितिः कथं वर्तते? यतो ये जिज्ञासवः प्रश्नकर्तारः सन्ति तेऽपि ज्ञानिनः सन्ति। ते क्रमबद्धान् प्रश्नान् कुर्वन्ति। पञ्चप्रश्नान् प्रथमं ते अकुर्वन्। नाट्यवेदः कथम् उत्पन्नः, कस्य कृते उत्पन्नः, अस्य कानि कानि अङ्गानि सन्ति, अस्य प्रमाणं किम्, अस्य प्रयोगः कथं भवति इति पञ्चप्रश्नाः तैः कृताः। भरतमुनिना उक्तं यत् अहं सर्वं व्याख्यानं करोमि। तेन पञ्चप्रश्नानां समाधाने कथं नाट्यवेदः उत्पन्नः इति प्रथमे अध्याये ब्रह्मणा कथं नाट्यवेदस्य सृष्टिः कृता। इन्द्रादयो देवाः ब्रह्माण्डम् उपस्थाय उक्तवन्तः यत् ये चत्वारो वेदाः सन्ति ते शूद्राणां कृते, स्त्रीणां कृते, अन्येषां जनानां कृते, सवर्णानां कृते तु ते सुलभाः सन्ति, अन्येषां वर्णानां जनानां कृते ते दुर्लभाः जाताः। अतएव नाट्यवेदस्य पंचमस्य सृष्टिर्भवता कृपया क्रियेत इति ब्रह्मा तैः प्रार्थितः। ब्रह्मणा समाधौ स्थित्वा चतुर्वेदाः स्मृताः। चतुर्भ्यो वेदेभ्यः एकैकशः एकैकं तत्त्वम् आदाय तेन पंचमो नाट्यवेदो निर्मितः। तो नाट्यवेदः पंचमः सार्ववर्णिकः वेदः तेन निर्मितः इति तत्र सार्ववर्णिकः इति पदम् आयाति प्रथमे अध्याये एव। सर्वेषां वर्णानां कृते नाट्यवेदः वर्तते। केवलं ब्राह्मणानां कृते, विप्राणां कृते एव अयं वेदो नास्ति, शूद्राणां कृतेपि भविष्यति। विश्वस्य सर्वस्याः मानवतायाः कृते विश्वे संसारे ये जनाः सन्ति, बालकाः वा, वृद्धाः वा, स्त्रियो वा, युवानो वा, दलिताः वा, सवर्णाः वा, सर्वेषां कृते नाट्यवेदो वर्तते। रङ्गमञ्चस्य द्वाराणि कस्यापि कृते अवरुद्धानि नैव भवन्ति इति सार्ववर्णिकोऽयं पञ्चमो वेदः इति तेन केषां कृते अयं निर्मितः इति प्रश्नस्यापि समाधानं तत्र जातम्। कथं निर्मितः? ब्रह्मणा देवानां प्रार्थनां श्रुत्वा नाट्यवेदो निर्मितः। तो अयं नाट्यवेदः कीदृशः अत्र धर्मोऽपि भवति, अर्थोऽपि भवति, कामोऽपि भवति इति विस्तरशो वर्णनं कृतं। दुःखार्तानां, श्रमार्तानां, शोकार्तानां, तपस्विनां विश्रामजननं लोके नाट्यमेतत् इत्यादि उक्तं। तस्य किं किं वैशिष्ट्यं तेन नाट्यस्य स्वरूपमपि तत्र प्रतिपादितम्। अतएव प्रश्नास्तु लघवः सन्ति। एकैकस्य प्रश्नस्य समाधाने भरतमुनिना बहु उक्तं। यतोहि नाट्येन बह्व्यः कलाः सम्बद्धाः भवन्ति। नाट्यस्य व्याख्याने नाट्यवेदः कथम् उत्पन्नः इति प्रश्नस्यैव व्याख्याने कीदृशं भवति नाट्यं, तस्य लक्षणं, स्वरूपं, किं किम् अस्य कार्यमिति सर्वं व्याख्यातम् इति पञ्चप्रश्नानां क्रमशः समाधानं कृतं। प्रथमे अध्याये कथम् उत्पन्नः, तेन अयं प्रश्नः समुत्पन्नः यत् नाट्यवेदस्य प्रयोगः, प्रथमः प्रयोगः यदा जातः तदा किं किं जातं। नाट्यवेदः ब्रह्मणा सृष्टः,
तस्य प्रयोगः क्रियतामिति भरतमुनिः आदिष्टः। प्रथमे प्रयोगे क्रियमाणे तत्र असुरैः विघ्नः कृतः, असुराः आक्रमणं कृतवन्तः। तेन रङ्गमञ्चस्य रक्षायै, नाट्यस्य रक्षायै नाट्यमण्डपः निर्मेयः इति विश्वकर्मा तत्र आदिष्टः। तर्हि मुनयः पृच्छन्ति यत् रङ्गमण्डपो यः निर्मितः, नाट्यगृहं यत् निर्मितं तत् कथं निर्मितं, तेन वास्तुशास्त्रदृष्ट्या समग्रस्य नाट्यमण्डपनिर्माणस्य विधिः भरतमुनिना द्वितीय अध्याये व्याख्यातः। तस्मिन्नेव विधौ तेन उक्तं यत् तत्र देवाः प्रतिष्ठिताः भवन्ति, तत्र देहल्यां नीतिः मृत्युश्च भवति। नेपथ्यगृहे यद् द्वारद्वयं भवति तत्र एकस्य द्वारस्य देहल्यां नेतिः, अपरस्य द्वारस्य देहल्यां मृत्युर्भवति। प्रेक्षागारः यः वर्तते यत्र सोपानक्रमेण तत्र सिटिंग अरेंजमेंट भवति, तत्र आसनानि भवन्ति, प्रेक्षकनिवेशः भवति, तत्र सागरः भवति, तत्र वरुणदेवता वर्तते, रङ्गपीठस्य मध्ये ब्रह्मा प्रतिष्ठितः भवति, पूर्वस्यां दिशि इन्द्रः वर्तते, विष्णुर्वर्तते, दक्षिणस्यां दिशि कुबेरः वर्तते इति सर्वेपि देवाः तत्र प्रतिष्ठिताः। तत्र रङ्गपीठोपरि ब्राह्ममण्डलं निर्मीयेत, तत्र गोलाकारं वर्ताकारं मण्डलं निर्माय तत्र केन्द्रे ब्रह्मा तत्र विराजते इति प्रति देवता कथं कुत्र कुत्र तस्य तस्याः देवतायाः तस्य देवस्य वा स्थितिर्भवेत् इति तत्र विस्तरशः प्रतिपादितं। तेनापि कथम् अस्माकं नाट्यं पाश्चात्यनाट्यपरम्परया विभिद्यते, परम्परायाः भिन्नता वर्तते, यत् अत्र समग्रापि सृष्टिः उपस्थिता भवति, यक्षाः, दानवाः, पिशाचाः सर्वे उपस्थिताः भवन्ति, वनस्पतयः तत्र सन्ति, देवाः तत्र सन्ति। मनुष्यः एकाकी नाट्यं नैव प्रयुङ्क्ते, नटः एकाकी न भवति, देवाः पश्यन्ति, देवानाम् आराधनं भवति, अत एव नाट्यं देवाराधनं भवति इति भरतमुनेः अभिप्रायः तत्र स्फोरितः वर्तते। यज्ञस्वरूपमिदं नाट्यं भवति, तत्रापि वेदिर्वर्तते, ब्राह्ममण्डलं भवति, देवाः तत्र आहूताः भवन्ति, देवाः प्रतिष्ठिताः भवन्ति इति सर्वं द्वितीये अध्याये, तृतीये अध्याये च रङ्गदेवतपूजनविधानाख्ये अध्याये प्रतिपादितम्। अनन्तरं च कथं प्रयोगाः मया कृताः इति भरतमुनिः नाट्यप्रयोगाणाम् ऐतिह्यमपि वर्णयति। मया समुद्रमन्थनो नाम समवकारः, त्रिपुरदाहो नाम डिमः इति रूपकद्वयं मया प्रथमं प्रयुक्तं। तो कीदृशं वैशिष्ट्यम् एतद् रूपकद्वयप्रयोगस्य आसीत्। तत्र भारती, सात्वती, आर्भटी इति वृत्तित्रयं, तिस्रो वृत्तयः, एतेषु प्रयोगेषु ये प्रयोगाः पूर्वं भरतमुनिना उक्ताः, किन्तु यदा कैलासपर्वतं गत्वा शिवस्य समक्षं स्वकीयाः प्रयोगाः तेन दर्शिताः, प्रयोगाः तेन शङ्करस्य समक्षं कृताः, यतोहि शङ्करो हि भगवान् नटराजः वर्तते। ब्रह्मा एव भरतमुनिम् उपदिष्टवान् यत् कैलासपर्वतं गत्वा शङ्करस्य समक्षम् एते प्रयोगाः त्वया दर्शनीयाः, प्रयोगान् कृत्वा शिवस्य पुरतः दर्शय। अतः भरतमुनिना ते प्रयोगाः स्वकीयाः शङ्करस्य समक्षं। कैशिकी वृत्तिरपि तत्र योज्या। एतत् सर्वं तु सुष्ठु वर्तते, किन्तु कैशिकी वृत्तिरपि अत्र योज्येत। कैशिक्या वृत्त्या योजनेन नाट्ये नृत्यस्य लालित्यस्य चारुतायाः समावेशः सञ्जातः। तेन नृत्यं कथम् आयातं, नृत्यस्य वर्णनं फिर अनन्तरं चतुर्थे ताण्डवलक्षणाध्याये कृतम्। अनन्तरं च पंचमे अध्याये पुनः पूर्वरङ्गविधिर् निरूपितः, यतोहि प्रतिप्रयोगं पूर्वरङ्गः क्रियेत इति तत्र भरतमुनिना निर्दिष्टम् उक्तं। ममापि प्रयोगेषु मया पूर्वं पूर्वरङ्गः कृतः, अत एव मुनयः पृच्छन्ति यत् पूर्वरङ्गः कीदृशः। अत एव प्रति अध्यायं मुनिना इत्थं भरतमुनिना नाट्यशास्त्रस्य प्रथमपञ्चाध्यायेषु आत्रेयादिभिर्मुनिभिः उपस्थापितानां पञ्चप्रश्नानां समाधानं कृतं। किन्तु एते ये पञ्चप्रश्नाः सन्ति ते अवान्तरप्रश्नैः सम्बध्यन्ते। पञ्चानां प्रश्नानां समाधाने विहिते नाना अवान्तरप्रश्नाः समुत्थिताः भवन्ति।
तैः अवान्तरप्रश्नैः पुनः पञ्चप्रश्नाः सम्पद्यन्ते इति प्रश्नपञ्चकस्य पुनरपि आदानं समाधानं च समग्रेऽपि नाट्यशास्त्रे जागर्ति संजायते वा। अतएव नाट्यवेदः कथं ब्रह्मन् उत्पन्नः कस्य वा कृते कत्यङ्गः किं प्रमाणश्च प्रयोगश्चास्य कीदृशः इति अनया कारिकया ये पंच प्रश्नाः समुपस्थापिताः। नाट्यवेदः कथम् उत्पन्नः कस्य कृते उत्पन्नः अस्य कति अङ्गानि भवन्ति प्रयोगः अस्य कानि प्रमाणानि किं प्रमाणमिदं नाट्यं प्रयोगः अस्य कीदृशः भवति इति ये पंच प्रश्नाः विहिताः तेषां समाधानम् आप्रथमात् अध्यायात् पंचमात् अध्यायात् च समाधानं तेषां विहितं किन्तु अवान्तरप्रश्नाः पुनः भवन्ति। तैः अवान्तरप्रश्नैः पुनरपि आदानं भवति एतेषां मूलपञ्चप्रश्नानां पुनश्च पञ्चप्रश्नाः अन्तिमे अध्याये अपि उपस्थाप्यन्ते। एवं च पञ्चपञ्चानाम् आवृत्तिः परावृत्तिः नाट्यशास्त्रे भवन्ति नाट्यशास्त्रे संजायते। तेन पंचात्मकता या नाट्यशास्त्रस्य नाट्यवेदस्य वर्तते सापि ध्वन्यते। यतो हि नाट्यप्रयोगे पञ्चावस्था भवन्ति आरम्भयत्नप्राप्त्याशा नेताप्तिफलागमाः इति पञ्चावस्था भवन्ति। नाटके रूपके रूपकप्रयोगे पंच अर्थोपक्षेपका भवन्ति विष्कम्भः प्रवेशकः चूलिका अङ्कास्यम् अङ्कावतारश्च इति पंच अर्थोपक्षेपकाः भवन्ति। पंचसन्धयो भवन्ति मुखं प्रतिमुखं गर्भः विमर्श उपसंहारश्च इति पंचसन्धयो भवन्ति। बहूनि तत्त्वानि नाट्यशास्त्रे यानि सन्ति पंचसु वर्गेषु तानि भवन्ति। अतएव पंचप्रश्नाः षष्ठे अध्याये पुनः मुनिभिः विहिताः। एतेषां पञ्चप्रश्नानां कथम् आविर्भावः भवति यद् पंचसु अध्यायेषु नाट्यमण्डपनिर्माणं भरतमुनिना प्रोक्तं। नाट्यवेदः कथम् उत्पन्नः नाट्यवेदस्य प्रयोगाय नाट्यमण्डपस्य निर्माणं कथं जातम् इति यदा निरूपितं तदा नाट्यमण्डपस्य निर्माणं कथं भवति इति अवान्तरप्रश्नः तत्र जागरितो भवति। तस्य नाट्यमण्डपनिर्माणविषयकप्रश्नस्य समाधाने क्रियमाणे तस्मिन् नाट्यमण्डपनिर्माणविधौ तत्र देवताः प्रतिष्ठापिताः नानाभागेषु। केचन देवताः स्तम्भेषु वसन्ति केचन देवताः देहल्यां वसन्ति काचन देवता अधिदेहलीं वसति काचन देवता सोपानाकृतिपीठकेषु प्रेक्षकनिवेशे वसन्ति। एवं च समग्रेपि नाट्यमण्डपे नानादेवतानां निवासः भवति। अनन्तरं च तासां देवानां वा पूजनं वर्णितं तृतीये अध्याये। एवं नाट्यमण्डपनिर्माणविषयकः प्रश्नः तत्र उत्थापितः। तेन अवान्तरप्रश्नः यदि तत्र देवाः सन्ति तेषां पूजनं कथं भवति। अतएव तृतीये अध्याये रङ्गदैवतपूजनम् इति शीर्षके देवपूजा वर्णिता। तत्र भरतमुनिना प्रोक्तं यद् मया पूर्वरङ्गः आदौ अनुष्ठितः यदा प्रथमः प्रयोगः कृतः अनन्तरं च शिवस्य सम्मुखं प्रयोगौ मया दर्शितौ द्वौ तत्र पूर्वरङ्गः प्रथमं मया विहितः। तेन पूर्वरङ्गविषयकः प्रश्नः जागर्ति यत् पूर्वरङ्गः कथं प्रयुज्यते। तत्र एतेषां भरतमुनिना विहितानां प्रयोगानां वर्णने रसभाव समन्विताः एते प्रयोगाः संजाताः इत्यपि भरतमुनिना प्रोक्तं। तेन रसभावविषयकः प्रश्नः जागर्ति यद् रसः कीदृशः भवति के रसाः भवन्ति। तो ये रसाः इति पठ्यन्ते नाट्ये नाट्यविचक्षणैः इति तेषां किं स्वरूपं रसाश्चैव कथं प्रोक्ताः भावाः कीदृशाः भवन्ति किं ते भावयन्त्यपि। तो रसानां नामानि और रसानां भावैः सह सम्बन्धः भावानां नामानि रसानां च भावानां सम्बन्धः। रसाः भावान् भावयन्ति भावा वा रसान् निष्पादयन्ति इति चत्वारः प्रश्नाः विहिताः मुनिभिः। ये रसा इति पठ्यन्ते
नाट्ये नाट्यविचक्षणैः रसत्वं केन वै तेषाम् इत्याख्यातुमर्हसि। के रसा नाट्ये पठ्यन्ते रसत्वं तेषां कथं भवति इति प्रश्नद्वयं। भावाश्चैव कथं प्रोक्ताः किं ते भावयन्त्यपि इति पुनः प्रश्नद्वयम्। एवं चत्वारः प्रश्नाः। विस्तरेण ब्रूहि ब्रह्मन् संग्रहं कारिकां निरुक्तं च इति पञ्चमं प्रश्नं ते उत्थापयन्ति इति पञ्चप्रश्नाः पुनः उपस्थापिताः। एतेषां पञ्चानां प्रश्नानां समाधाने क्रियमाणे भरतमुनिना प्रोक्तं यद् रसादृते कश्चनापि अर्थो नैव प्रवर्तते नाट्ये। अतएव रसे समस्तं नाट्यं समाहितं। समस्तस्य नाट्यस्य यानि यानि तत्त्वानि ते रसप्रयोगे क्रियमाणे आविर्भवन्ति, रसे एव निमग्नानि भवन्ति। अतएव रसे समग्रं नाट्यतत्त्वं विश्रान्तम्। अतएव प्रथमं नाट्ये किं किं विश्रान्तं, कानि कानि तत्त्वानि नाट्ये भवन्ति इत्यपि वक्तव्यम्। अतएव षष्ठाध्यायस्य दशमकारिकायां रसाभावाय अभिनया धर्मी वृत्तिप्रवृत्तयः सिद्धिस्वरास्तथा तोद्यं गानं रङ्गश्च संग्रहः इति 11 तत्त्वानि नाट्यसंग्रहकारिकायां प्रोक्तानि। तो रसाभावः अभिनया धर्मी वृत्तिः प्रवृत्तयः इति पञ्चतत्त्वानि बहुवचने कीर्तितानि। बहूनि भवन्ति, रसाः बहवः भवन्ति, भावाः बहवः भवन्ति, प्रत्ययो प्रवृत्तयोपि बह्व्यो भवन्ति। धर्मीद्वयम् अवश्यं भवति, किन्तु भेदोपभेदैः नानात्वं तत्र भवति इति बहुत्वं सर्वेषां तत्त्वानां प्रतितत्त्वं तत्र वर्तते। वृत्तीनां चत्वारो भेदाः, प्रवृत्तीनां चत्वारो भेदाः, नायकानां चत्वारो भेदाः। एवं मूलरसाः चत्वारः सन्ति, पुरुषार्थाः चत्वारः सन्ति। एतेषां चतुर्णां मूलरसानां शृङ्गार रौद्र वीर बीभत्साख्यानां प्रत्येकं रसस्य एकेन एकेन पुरुषार्थेन सम्बन्धो भवति। ये चत्वारो नायकाः सन्ति, धीरोदात्तः, धीरललितः, धीरशान्तः, धीरोद्धतश्च, तेषामपि प्रत्येकं चतुर्भिः मूलरसैः सम्बन्धो भवति। धीरललितस्य नायकस्य शृङ्गारेण, धीरोद्धतस्य रौद्रेण, धीरोदात्तस्य वीरेण, धीरशान्तस्य शान्तेन रसेन, बीभत्सेनापि सम्बन्धो भवति। एवं च चतुर्णां व्यूहाः नाट्ये भवन्ति, पञ्चानां व्यूहाः भवन्ति। एतेन सर्वं निखिलमपि ब्रह्माण्डं क्रोडीकरोति नाट्यं। चतुर्भिः पञ्चभिः क्वचित् सप्तभिः नवभिर्वा एवं चतुष्षष्टिं यावत् एतेषां व्यूहाः नाट्ये प्रवर्तन्ते। चतुष्षष्टिः अलङ्काराः भवन्ति, चतुष्षष्टिः सन्ध्यङ्गानि भवन्ति। बहूनि तत्त्वानि चतुष्षष्टिर्भवन्ति। एवं च समग्रं जीवनं समग्रं ब्रह्माण्डं नाट्ये विश्राम्यति इति एताभिः संख्याभिः भरतमुनिः बोधयति। लयः कश्चन वर्तते, जीवनस्य लयः, ब्रह्माण्डस्य लयः। एताभिः संख्याभिः एकमपि तत्र भवति, द्वौ अपि तत्र भवतः, त्रयः तत्र भवन्ति इति संगीताध्याये बहूनि तत्त्वानि त्रीणि प्रोक्तानि। क्वचित् द्वौ तत्त्वौ द्वे तत्त्वे भवतः। तो एताभिः संख्याभिः या अन्वितिर्वर्तते एतेषां तत्त्वानाम् 11 तत्त्वानि यानि सन्ति तत्र चत्वारो वृत्तयः, चतस्रः प्रवृत्तयः इति कानिचित् तत्त्वानि चत्वारि कानिचित् पञ्च भवन्ति। स्वराः 7 भवन्ति, नानातत्त्वानि अन्यानि 7 भवन्ति इति सर्वेषाम् अन्वितिः सम्बन्धः, परस्परं सम्बन्धः नाट्यसङ्ग्रहस्य यानि 11 तत्त्वानि सन्ति तान्यपि परस्परम् अनुस्यूतानि तेषां सम्प्लवः जायते। रसाभावा अभिनया सर्वे समन्विताः प्रयुज्यन्ते। तो कुत्र कस्य विन्यासः विनियोगः स्यात् इति क्रमः तत्र निर्धारयितुं न शक्यते। सर्वत्र भावाः प्रवर्तन्ते, सर्वत्र अभिनयाः तत्र तदनुसारेण अनुस्यूताः भवन्ति। तो क्रमः भवत्यपि क्रमो न भवत्यपि इत्यपि वक्तुं शक्यते, यतोहि सम्प्लवात्मकता वर्तते।
रसाभावाय अभिनया धर्मी वृत्ति प्रवृत्तय सिद्धि स्वरास्तथा तोद्यम गानं रंगश्च संग्रहः इति एकादशतत्त्वानां निर्वचने कश्चन क्रमः वर्तते। रसः सूक्ष्मतमं तत्त्वं वर्तते। कविसंविति रसो भवति, अभिनये प्रवृत्तमाने नटे रसो भवति, रंगमंचे रसो भवति, नाटके रूपके प्रयुज्यमाने रसो भवति, सहृदयस्य रसास्वादकाले रसः पुनः आविर्भवति। तो नई रसाद् ऋते कश्चिदर्थः प्रवर्तते, रसात्मकता तो सर्वत्र आद्यन्तम् अनुस्यूता। अतएव रस सूक्ष्मतमं तत्त्वं रसः वर्तते, परिणतौ अपि रसः वर्तते। यथा बीजात् भवेत् वृक्षः, वृक्षात् पुष्पं फलं तथा मूलं रसाः सर्वे तेभ्यो भावाः व्यवस्थिताः और भावेभ्यो पुनः रसाः भवन्ति इति सर्वं संप्लवात्मकं वर्तते। रसे हि भावाः, भावेभ्यः पुनः रसाः, रसेन सर्वं निष्पाद्यमानं और सर्वेण पुनः रसे परिणति इति एतादृशी विलक्षणैव संरचना नाट्यस्य प्रयुज्यमानस्य भवति। एतादृशी विलक्षणैव संरचना निखिलस्य ब्रह्माण्डस्य भवति। एकस्मिन् सूक्ष्मतमे तत्त्वे सर्वम् अनुस्यूतं, तस्मात् सूक्ष्मतमात् तत्त्वात् सर्वस्य आविर्भावः, पुनः तस्मिन् सूक्ष्मतमे तत्त्वे सर्वस्य विश्रान्तिः इति ब्रह्माण्डस्य या संरचना वर्तते सा संरचना नाट्यस्य प्रयुज्यमानस्य नाट्यस्य भवति इति कृत्वा ब्रह्माण्डस्य लयः, ब्रह्माण्डस्य संरचना नाट्येपि प्रतिबिम्बिता जायते इति महावाक्यायमानत्वं नाट्यस्य भवति। महावाक्यायमानत्वं च एतस्य प्रतिपादनात्मकस्य नाट्यशास्त्रस्य भवति। महावाक्यायमानत्वं च नाट्यवेदस्य भवति इत्युक्त्वा नाट्यस्य, नाट्यवेदस्य, नाट्यशास्त्रस्य च महावाक्यायमानतां प्रतिपाद्य अत्रैव विरमामि। धन्यवादाः।